श्री तपोवन षट्कम् रागं बौली। व्याप्तं जगद्येन चिदात्मभावात् रज्ज्वा यदा हिर्यिसरासरं यत् सन्यस्य सर्वं च सदात्मभावे स्वयं समस्तं च बभूव यस्तु निस्सङ्क निर्मुक्तिपदं प्रबध्य ब्रह्मात्मभावेन विराजितो यः श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। अखण्डभाव शिवरूपतत्त्वः सितिस्वभाव परमात्मसत्यः सत्यस्य सत्य सुधियैव गम्यः परप्रधानात् परमेश्वरो यः आत्यन्तहीनो निरपेक्ष दीप्तिः स्वतः स्वरूपेण विपुल्लितो यः श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। मन्दुन्न सख्यो मनसा कदाचित् वक्तुन्न केनापि तथा न वाचा बोतुञ्ज भुक्त्यादिददान सख्यो भुक्त्यादिसाक्षी खलु केवलो यः सर्वेन्द्रियादीदपदस्थितोऽपि सर्वेन्द्रियप्रेरयिता परो यः श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। शुद्धादिशुद्धं च सदा प्रबुद्धो विश्वेश्वरो विश्वपरप्रसन्नः व्यापी परब्रह्मणि मोतमानो वेदान्तसारस्वतीयां शरण्यः एको वशी सर्वभूतातिवासः सर्वादिवः सर्वजीवात्मको यः श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। असप्तमस्पर्शमरूपवच्छ तदारसं नित्यमकन्दवच्छ निरञ्जनं नित्यनिरीगमेघं भुक्ते परं निर्गुणशत्रुवञ्च गुह्यं कबीरं गगनोपमं यं पश्यन्ति निर्दूतमला यदीन्द्राः श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। तेजोमयं दिव्यममेयशक्तिं सनातनं शान्तमनामयं च अद्वैतमाश्चर्यं चिन्त्यरूपं परात्परं नित्यम् आनन्दमात्यं ज्ञानप्रकाशेन विसुप्तसत्त्वो यं पश्यति स्वात्मनि चिन्त्यमानम् श्रीसौम्यकाची च महेश्वराय तस्मै नमः स्वामी तपोवनाय। श्री गुरु
பாதாரவிந்தமே சரணம் சரணம் சரணம்.